बेंगलुरुनगरस्थिते संस्कृतभारत्याः अक्षर इत्याख्ये मुख्यालये प्रगतप्रशिक्षणवर्गस्य शुभारम्भः जातः। अवधेयं यत् संस्कृतभारती तादृशं सङ्घटनमस्ति यत् हि संस्कृतभाषां जनभाषां कर्तुं कार्यं करोति। एतस्मिन् क्रमे संस्कृतसम्भाषणशिबिराणि समेत्य एतत् सङ्घटनं विविधान् प्रशिक्षणकार्यक्रमान् प्रकल्पान् च आयोजयति। तत्रैव प्रशिक्षकाणां प्रशिक्षणाय प्रगतप्रशिक्षणवर्गः प्रतिवर्षम् आयोज्यते। एतस्य वर्गस्य उद्घाटनसत्रे उद्यमपतिः विजयसिंहः तत्र मुख्यातिथिः आसीत्। संस्कृतभारत्याः अखिलभारतीयः अध्यक्षः अखिलभारतीयः प्रशिक्षणप्रमुखः च उद्घाटनसत्रे उपस्थितौ आस्ताम्। वर्गेऽस्मिन् विविधेभ्यः राज्येभ्यः मन्त्री संघटनमन्त्री प्रशिक्षणप्रमुखाः सहभागितायै उपस्थिताः सन्ति। प्रगतप्रशिक्षणवर्गस्य एतस्य विवरणम् अथ उद्देश्यं संस्कृतभारत्याः सह प्रशिक्षणप्रमुखः संसूचितवान्। वर्गे विभिन्न प्रकारकाणि चिन्तनानि भविष्यन्ति। तत्र संस्कृतशिक्षणं संघटनस्य च दृढीकरणम् एतद्वयं कथं भवेत्, कथं वयं संस्कृतं भाषारूपेण जनपर्यन्तं प्रापयेम, संस्कृतभारत्याः लक्ष्यं कथं स्पष्टतरम् अस्मासु भवेत् इत्यादिषु विषयेषु चर्चा भविष्यति, पाठनं भविष्यति, मननं च भविष्यति। अतः एषः वर्गः अत्यन्तं लाभकरः अस्ति। प्रतिवर्षमपि एषः वर्गः भवति, किन्तु निर्दिष्टम् उत्तरदायित्वं येषाम् अस्ति तानेव आहूय वयम् एतं वर्गं कुर्वन्तः स्मः।